महा गौरी गणादि देवतः पूजर्थं संध्याः समयः पूजर्भिः ध्यानः आवाहनादिः षोडोपचाराः अपचाराः पूजाः विधानाः करिष्ये। निर्विघ्नेनान्द्रियः गणपतिपूजानां करिष्ये। आवाहयतथा विश्वेदेवाभ्यो नमः तथा देवताभ्यो नमः तदस्य विष्णुं मुद्राय वेदसां वेदोद्गारः कदाः तदस्य नमः तदस्य विष्णुं मुद्राय वेदसां वेदोद्गारः आयेषाः गङ्गेशाः यमुनेशाः गोदावरी कावेरी जलेश्वरी अस्मृतिं बलोः शिरो भवः वरदो भवः सुमुखो भवः पवित्रेण पवित्रद्वानाद्रः अपवित्रपवित्रोनाः सर्वाभूतस्वधीनन्दवा समृद्धि నీళ్ళలోనే ఓమ రాసి ఆ భూతోని మీ ఉన్న ప్లేస్లో చుట్టి నీళ్ళు చల్లండి. ఓం పవిత్రేణ మీ ఉన్న ప్లేస్ అపవిత్ర పవిత్ర పూజ సామాన్ మీ పూజ సామాన్ ఏంటంటే పూజా ధ్రువాన్ని సంపోష్యానః ఇది ఆత్మానః ఇది ఆత్మానః సంపోష్యానః అపవిత్ర పవిత్రోనాం సర్వాభూతమేశ్వరీరంగా సభా సమృద్ధి చేతిలో రెండు అక్షింతలు వేసుకొని సంవర్ణం సాగాలి. ఓం గణానాద్వాః గర్భన్యసరాజ్యమృణ్యోరుణ్యార్థః ఆశ్చావేశ్యాద్వాః సర్వః మంగళమాంగళ్యే శుభే శోదరేభే శరణ్యేతిభ్రేభే నారాయణే నమోస్తుతే. ఆవాయుతా శ్రీ అనిద్రాగణదాభ్యో నమః. श्री हरिद्राघृताभ्यो नमः. ध्यायामि श्री हरिद्राघृताभ्यो नमः. ध्यायामि ध्यानं सर्वयामि आवायामि आसन सर्वयामि हरिद्राघृताभ्यो नमः. मूर्धल स्वामवार नीली लक्ष्मी पिछी बोले आवाहिता श्री हरिद्राघृताभ्यो नमः. ध्यायामि ध्यानं सर्वयामि आवायामि आसन सर्वयामि अस्यो अर्चन सर्वयामि पादिहो पाद्यं सर्वयामि. आवायुता श्री हरिद्राघृताभ्यो नमः. नानाविधा रत्नः विपासं सर्वयामि. स्नानानाद्रः अभूतोने ऐसा नहीं चला आबोधेनां गणवोर्धबोध सर्वभूतानां भूतेवस्याहि नारायणीनानन्दस्या श्री हरिद्राघृताभ्यो नमः. स्नानं सर्वयामि स्नानानाद्रः आचमनीयं सर्वयामि. वस्त्रोद्वाराणः अवस्त्रमे यज्ञोपवीतः पवित्रं तेजो ब्रह्म ऐश्वर्यपदार्थ रहितं प्रबोधश्वरीनाथं श्री महागर्वेनां श्री हरिद्राघृताभ्यो नमः. वस्त्रानाद्रः अच्युतानां सर्वयामि. अलङ्कारार्थे चिन्तनं गन्धद्वाराः गुरादिश्याः हितपुष्यां वर्षणेः ईश्वरीरं प्रभूतानाः स्वामियोः पद्मये श्रीम चन्दनं समर्पयामि. चन्दनद्वारानाद्रः हरिद्वार श्रीशुन्नं सर्वयामि. हेमस्यानान्द्रियैः महागर्भताभ्यो नमः. चन्दनद्वारानाद्रः श्रीशुन्नं सर्वयामि. श्री महागर्भताभ्यो नमः. चन्दनद्वारानाद्रः हरिद्वार श्रीशुन्नं सर्वयामि. श्रीशुन्नद्वारानाद्रः पुष्पोद्वारानाद्रः पुष्पं समर्पयामि. ओम केशवाय नमः. ओम नारायणाय नमः. ओम माधवाय नमः. ओम गोविन्दाय नमः. विष्णवे नमः. मधुसूदनाय नमः. त्रिविक्रमाय नमः. वामनाय नमः. श्रीधराय नमः. प्रेषाय नमः. पद्मनाभाय नमः. दामोदराय नमः. गन्धर्षणाय नमः. वज्रद्वाय नमः. अनिरुद्धाय नमः. पुरुषोत्तमाय नमः. अजोदस्याय नमः. नरसिंहाय नमः. अच्युताय नमः. जनार्दनाय नमः. गोविन्दाय नमः. हरे नमः. श्री कृष्ण ब्रह्मणे नमः. आवाहिता श्री महागणपताभ्यो नमः. नानाविध परिमल वस्त्र
पुष्पं समर्पयामि पुष्पोद्वानाद्रं धूपोद्वानाद्रं धूपाद्रापयामि हेमस्य रात्रि महागरुडाभ्यां